लोकात्मा त्रिलोकेश केशवः केशिवः कान्तकृतागमः अनिर्देश वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मेदजोधन्य सत्यमेधाधराधरः तेजो ऋषो द्विजितः सर्वशस्त्रमुद्रामणः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाचसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्द पर्जन्य पावनो निलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुजिशत्रुतापनः न्यग्रोधो दुम्बरो शास्त्राश्चाणूराग्रनिषूदनः सहस्राक्षी सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनमोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्सृशस्तूलो गुणभृन्युर्गुणो महान् अधृतः